श्री स्वामी समर्थ कालभैरवष्टक् शिवहर शङ्कर नमामि शङ्कर शिवशङ्कर शम्भो हे गिरिजापति भवानि शङ्कर शिवशङ्कर शम्भो देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्मरं भवब्दितारकम्परम् नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनात् कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादितारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विच्छित्रताण्डवं प्रियं काशिकापुराधिनात् कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनि णन्मनोज्ञ हेम किङ्किनीलसत्कटिं काशिकापुराधिनाथ कालभैरवंभजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम्भुम् स्वर्णवर्णशेषपाशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादुयुग्मकं नित्यमं द्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणम् काशिकापुरे धिनाल भैरवं भजे अट्टहास भिन्न पद्मकोश सतती दृष्टिपात नाप जाल मुग्र शाससनम अष्ट सिद्धिदायकम कपाल का मलिकंदनम काशिकापुराधिनाथ काल भैरवंभे भूतसंगशालीर्तिदायक काशीवास लोकपुण्य पाप शोधक नीति जगत्पतिम काशिकाधि काल भैरवंजे काल पठ न्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरतं श्रीकालभैरवष्टकं सम्पूर्णं श्रीस्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरं नारदादियोगिरुन्धवन्दितं दिगम्बरं कालभैरवं काल भजे भानुकोटिभास्वरं भवद्ब्दितारकं परम् नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनात् कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं भी विचित्रताण्डवं प्रियं काशिकापुराधिनात् कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्

राधिना काल भैरवं भजे अट्टहास भिन्न पद्मकोश सतती दृष्टिपात नाप जाल मुग्र शाससनम अष्ट सिद्धिदायकं कपालम काशिकापुराधिनाथ काल भैरवंभे भूतसंगशालीर्तिदायक काशीवास लोकपुण्य पाप शोधक नीति जगत्पतिम काशिकापुराधि काल भैरवे काल पठ न्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्सन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरतं श्रीकालभैरवष्टकं सम्पूर्णं श्रीस्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्परं भवद्ब्दितारकं परम् नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनि हेम किङ्किनीलसत्कटिम् काशिकापुराधिनात् कालभैरवंभजे धर्मसेतुपालकम्पाशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवंभजे रत्नपादुकाप्रभाभिरामपायुग्मकम् नित्यमं द्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालद्रष्टमोक्षनं काशिका धिनाल भैरवं भजे अट्टहास भिन्न पद्मंडकोश संतति दृष्टिपात नष्टाग्र शासनम अष्ट सिद्धिदायक कपालम का काशिकापुराधिनाथ काल भैरवं भजे भूतसंग विशालीर्तिदायक काशीवास लोकपुण्य नितिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवंभजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्सन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरसं श्रीकालभैरवष्टकं सम्पूर्णं श्री स्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनात् कालभैरवं भजे भानुकोटिभास्वरं भवब्दितारकम्बरं नीलकण्ठमिप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनात् कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विच्छित्रताण्डवं प्रियम् काशिकापुराधिनाथ कालभैरव भजे भुक्तिमुक्तिदायकं प्रशस्त चारु विग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्मणन् मनोज्ञ हेम किङ्किनीलसत्कटिं काशिकापुराधिनाथ कालभैरवंभजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे, काशिकापु काल भजे। रत्नपादुकाप्रभाभिरामपायुग्मकं नित्यम मिष्ट दैवतं निरञ्जनम् मृत्युदर्पनाशनं कराल द्रष्टमोक्षणम् काशिकापुराधिनाथ कालभैरवंभजे अट्टहास भिन्न पद्मजाण्डकोश सन्तति दृष्टिपात नष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकम् कपालमालिकन्धनं काशिकापुराधिनात कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकम् काशीवासलोकपपुण्यपापशोधकं विभुं नितिमार्ग कोवि पुरातनं जगत्पतिं काशिकापुराधिनाथ काल भजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ् ध्रुवम् इति श्रीमत् श्रीमच्छङ्कराचार्यविरजम् श्रीकालभैरवष्टकं श्री स्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवब्दितारकम्परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विच्छित्रताण्डवं प्रियम् काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्त चारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विणिक्वणन् मनोज्ञ काशिकापुराधिनात् कालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनात् कालभैरवं भजे रत्नपादुकाप्रभाभिरामपागयुग्मकं नित्यमं द्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणं काशिकापुराधिनात् कालभैरवं भजे अट्टहास भिन्नपद्मजाण्डकोशसन्तति दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं का काशिकापुराधिनाथ भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकमिवुं नितिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ काल भजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोपदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरचितं श्रीकालभैरवष्टकं श्री स्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्परं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवम्भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विच्छित्रताण्डवं प्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञ हेमकिङ्किणीलसत्कटिम् काशिकापुराधिनात् भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनात् कालभैरवं भजे रत्नपादुकाप्रभाभिरामपागुयुग्मकं नित्यमं द्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षनं काशिकापुराधिनाथ कालभैरवंभजे अट्टहास भिन्नपद्मजाण्डकोशसन्तति दृष्टिपात नष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धनं का काशिकापुराधिनात कालभैरवंभजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नितिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनात कालभैरवंभजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनम् विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरचितम् श्रीकालभैरवष्टकं श्री स्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरं नारदादियोगिरुन्धवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्परं भवद्दितारकम्परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनात् कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विच्छित्रताण्डवं प्रियं काशिकापुराधिनात् कालभैरवं भजे मुक्तिमुक्तिदायकं प्रशस्त विग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्मणन् मनोज्ञ हेम किङ्किनीलसत्कटिं काशिकापुराधिनात् कालभैरवंभजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनात् कालभैरवं भजे रत्नपा दुकाप्रभाभिरामपागुयुग्मकं नित्यमं द्वितीयमिष्ट दैवतं निरञ्जनम् मृत्युदर्पनाशनं कराल द्रष्टमोक्षणम् काशिकापुराधिनाथ भजे अट्टहासभिन्नपद्मजाण्डकोश सन्तति अष्टसिद्धिदायकं कपालमालिकन्धनम् काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोक पुण्यपापशोधकम् विभुं नितिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ काल भजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरतं श्रीकालभैरवष्टकं सम्पूर्णं श्रीस्वामी समर्थ ओ। देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरं नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवब्दितारकम्परम् नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विच्छित्रताण्डवं प्रियं काशिकापुराधिनात् कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिकु णन्मनोज्ञ हेम किङ्किनीलसत्कटिं काशिकापुराधिनाथ कालभैरवंभजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम्णशेषपाशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवं भजे, काशि काल भजे। रत्नपादुकाप्रभाभिरामपागुयुग्मकं नित्यमं द्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणम् काशिकापुर धिनाल भजे अट्टहास भिन्न पद्मकोश संतति दृष्टिपात जाल मुग्र शासनम अष्ट मालिकंधरम कपालम पुराधिनाथ काल भूत विशाल भूतसंगशालीर्तिदायक काशीवास पुण्य पाप शोधक नीति मगकोविदम पुरातनम जगत्पतिम पुराधिनाथ काल भजे काल भैरव पठ न्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरचितं श्रीकालभैरवष्टकं सम्पूर्णं श्रीस्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्परं भवद्ब्दितारकम्बरम् नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनात् कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनात् कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्त चारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञ हेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादुयुग्मकं नित्यमं द्वितीयमिष्ट दैवतं निरञ्जनं मृत्युदर्पनाशनं कराल द्रष्टमोक्षणं काशिकापुराधिनाथ कालभैरवंभजे अट्टहासभिन्नपद्मजाण्डकोशसन्तति दृष्टिपात नष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं का काशिका कापुराधिनाथ भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नितिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनात् काल भजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ् ध्रुवम् इति श्रीमच्छङ्कराचार्यविरजतं श्रीकालभैरवष्टकं सम्पूर्णं श्रीस्वामी समर्थ देवराजसेव्यमानपावनाङ्गिपङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्परं परं नीलकण्ठमिप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवम्भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञ हे मकिङ्किणीलसत्कटिम् काशिकापुराधिनात् भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनात् कालभैरवं भजे रत्नपादुकाप्रभाभिरामपागुयुग्मकं नित्यमं द्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षनं काशिकापुराधिनात् कालभैरवं भजे अट्टहास भिन्नपद्मजाण्डकोशसन्तति दृष्टिपात नष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं का काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नितिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवंभजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनम् विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरचितं श्रीकालभैरवष्टकं श्री श्रीस्वामी श्री समर्थ देवराजसेव्यमानपावनाङ्पङ्कजं व्यालयज्ञसूत्रमेन्दुशेखरं कृपाकरम् नारदादियोगिरुन्धवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवब्दितारकम्परम् नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विच्छित्रताण्डवं प्रियं काशिकापुराधिनात कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञ हेम किङ्किनीलसत्कटिं काशिकापुराधिनात् कालभैरवंभजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनात् भजे, काशिकापु भजे। रत्नपादुकाप्रभाभिरामपायुग्मकं नित्यमं द्वितीयमिष्टदैवतं निरञ्जनं मृत्युद र्पनाशनम् कराल द्रष्टमोक्षणम् काशिकापुराधिनाथ कालभैरवं भजे अट्टहास भिन्न पद्मजाण्डकोश सन्तति दृष्टिपात नष्टपासिद्धिदायकम् काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकम् विशालकीर्तिदायकम् काशीवास लोकपुण्यपापशोधकं विभुम् नितिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधि कालभैरवंभजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमत् श्रीमच्छङ्कराचार्यविरसं श्रीकालभैरवष्टकं सम्पूर्णम् श्री स्वामी समर्थ